राम। अस्तु आरम्भं कुर्मः वा। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। तृतीयाध्यायः चतुर्थः पादः आदितः पाठनीयः। अनुवदतु पाठयामि। धातुसम्बन्धे प्रत्ययाः धातुसम्बन्धे प्रत्ययाः क्रियासमभिहारे लोट् लोटो क्रियासमभिहारे लोट् लोटो क्रियासमभिहारे लोट् लोटो हिस्वौवाच तद्ध्वमोः हिस्वौवाच तद्ध्वमोः क्रियासमभिहारे लोट् लोटो हिस्वौवाच तद्ध्वमोः क्रियासमभिहारे लोट् लोटो हिस्वौवाच तद्ध्वमोः क्रियासमभिहारे लोट् लोटो हिस्वौवाच तद्ध्वमोः समुच्चयेऽन्यतरस्याम् यथा विध्यनुप्रयोगः पूर्वस्मिन् समुच्चये सामान्यवचनस्य छन्दसि लुङ्लङ्लिटः लिङर्थे लिङर्थे लेट् उपसंवादाशङ्कयोश्च तुमर्थे सेसेन क्षेकसेन अध्ययन् शध्यैन्तवैतवेङ्तवेनः तुमर्थे सेसेन क्षेकसेन अध्ययन् तुमर्थे सेसेन क्षेकसेन तुमर्थे सेसेन क्षेकसेन शध्यैन्तवैतवेङ्तवेनः तुमर्थे सेसेन क्षेकसेन अध्ययन् शध्यैन्तवैतवेङ्तवेनः तुमर्थे सेसेन क्षेकसेन अध्ययन् शध्यैन्तवैतवेनः
तुमर्थे से न सेन क्षे कसेन अध्यैन कध्यैन शध्यैन तवें तवेनः प्रयैरोहिष्यै अव्यथिष्यै प्रयैरोहिष्यै अव्यथिष्यै दृशे विख्ये च दृशे विख्ये च शकिनमुल्कमुलौ शकिनमुल्कमुलौ ईश्वरे तोऽसुङ्कसुनौ ईश्वरे तोऽसुङ्कसुनौ कृत्यार्थे तवैकेन्यत्वनः कृत्यार्थे तवैकेन्यत्वनः अवचक्षे च अवचक्षे च भावलक्षणे स्थेन् कृञ्वदि भावलक्षणे स्थेन्क्रीवदि चरिहुतमिजनिभ्यस्तोऽसुन् चरिहुतमिजनिभ्यस्तोऽसुन् भावलक्षणे स्थेन् कृञ्वदि चरिहुतमिजनिभ्यस्तोऽसुन् भावलक्षणे स्थेन्क्रीवदि चरिहुतमिजनिभ्यस्तोऽसुन् भावलक्षणे स्थेन्क्रीवदि चरिहुतमिजनिभ्यस्तोऽसुन् त्रिपितृदोः कसुन् सृपितृदोः कसून् अलङ्खल्वोः प्रतिषेधयोः प्राचाङ्क्त्वा अलङ्खल्वोः प्रतिषेधयोः प्राचान्त्वा अलङ्खल्वोः प्रतिषेधयोः प्राचान्त्वा उदीचामाङो व्यतिहारे उदीचामाङो व्यतिहारे परावरयोगे च परावरयोगे च समानकर्तृकयोः पूर्वकाले समानकर्तृकयोः पूर्वकाले आभीक्ष्ण्येन मुल्च आभीक्ष्ण्येण मुल्च न यद्यनाकाङ्क्षे न यद्यनाकाङ्क्षे विभाषाग्रे प्रथमपूर्वेषु विभाषाग्रे प्रथमपूर्वेषु कर्मण्याक्रोशे कृञः खमुञ् कर्मण्याक्रोशे क्रियः खमुन् स्वादुमिणमुल् अन्यथैवं कथमित्थंसु अन्यथैवं कथमित्थंसु प्रयोगश्चेत् सिद्धाप्रयोगश्चेत् अन्यथैवं कथमित्थंसु सिद्धाप्रयोगश्चेत् अन्यथैवं कथमित्थंसु सिद्धाप्रयोगश्चेत् यथा तथयोरसूया प्रतिवचने यथा तथयोरसूया प्रतिवचने कर्मणि दृशिविदोः साकल्ये कर्मणि दृशिविदोः साकल्ये यावति वित्तजीवोः
यावति विन्दजीवोः यावति विन्दजीवोः चर्मोदरयोः पूरेः चर्मोदरयोः पूरेः चर्मोदरयोः पूरेः वर्षप्रमाण ऊलोपश्चास्यान्यतरस्याम् वर्षप्रमाण ऊलोपश्चास्यान्यतरस्यां वर्षप्रमाण ऊलोपश्चास्यान्यतरस्यां चेलेक्नोपेः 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 निमूलसमूलयोः कषः निमूलसमूलयोः कषः निमूलसमूलयोः कषः शुष्कचूर्णरूक्षेषु पिशः शुष्कचूर्णरूक्षेषु पिशः शुष्कचूर्णरूक्षेषु पिशः समूलाकृतजीवेषु हन्कृङ्ग्रहः समूलाकृतजीवेषु हन्क्रीङ्ग्रहः समूलाकृतजीवेषु हन्क्रीङ्ग्रहः करणे हनः करणे हनः करणे हनः स्नेहने पिशः स्नेहने पिशः स्नेहने पिशः हस्ते वर्तिग्रहोः हस्ते वर्तिग्रहोः हस्ते वर्तिग्रहोः स्वे पुषः स्वे पुषः स्वे पुषः अधिकरणे बन्धः अधिकरणे बन्धः अधिकरणे बन्धः संज्ञायाम् संज्ञायां संज्ञायां कर्त्रोर्जीवपुरुषयोर्निशिवहोः कर्त्रोर्जीवपुरुषयोर्नशिवहोः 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 ऊर्ध्वेषु शिपूरोः ऊर्ध्वेषु शिपूरोः ऊर्ध्वेषु शिपूरोः उपमाने कर्मणि च उपमाने कर्मणि च उपमाने कर्मणि च कक्षादिषु यथा विध्यनुप्रयोगः कषादिषु यथा विध्यनुप्रयोगः कषादिषु यथा विध्यनुप्रयोगः उपदंशस्तृतीयायाम् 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 हिंसार्थानां च समानकर्मकाणाम् हिंसार्थानां च समानकर्मकाणाम् हिंसार्थानां च समानकर्मकाणाम् सप्तम्याञ्चोपपीडरुधकर्षः सप्तम्यां चोपपीडरुधकर्षः सप्तम्यां चोपपीडरुधकर्षः समासक्तौ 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 प्रमाणे च प्रमाणे च प्रमाणे च अपादाने परीप्सायाम् अपादाने परीप्सायाम् अपादाने परीप्सायाम् द्वितीयायाञ्च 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 स्वाङ्गे ध्रुवे स्वाङ्गे ध्रुवे स्वाङ्गे ध्रुवे परिक्लिश्यमाने च परिक्लिश्यमाने च परिक्लिश्यमाने च विशिपतिपदि स्कन्दाम् विशिपतिपदिस्कन्दाम् विशिपतिपदिस्कन्दाम् व्याप्यमाना सेव्यमानयोः व्याप्यमाना सेव्यमानयोः
व्याप्यमाना सेव्यमानयोः विशिपतिपदि स्कन्दां व्याप्यमाना सेव्यमानयोः विशिपतिपदिस्कन्दां व्याप्यमाना सेव्यमानयोः विशिपतिपदिस्कन्दां व्याप्यमाना सेव्यमानयोः अस्य तितृषोः क्रियान्तरे कालेषु अस्य तितृषोः क्रियान्तरे कालेषु अस्य तितृषोः क्रियान्तरे कालेषु नाम्न्यादिशिग्रहोः नाम्न्यादिशिग्रहोः अव्यये यथाभिप्रेताख्याने अव्यये यथाभिप्रेताख्याने कृञः त्वाणमुलौ क्रियः त्वाणमुलौ अव्यये यथाभिप्रेताख्याने कृञः त्वाणमुलौ अव्यये यथाभिप्रेताख्याने क्रियः त्वाणमुलौ अव्यये यथाभिप्रेताख्याने क्रियः त्वाणमुलौ तिर्यच्यपवर्गे तिर्यच्यपवर्गे अत्र अद्य समापयामः पाठम् अभ्यासकक्ष्याम् इतः परम् अनुवर्तयामः तृतीयाध्यायस्य तृतीयपादस्य 1,100 ततः अभ्यासः भविष्यति जानकी भगिनी अनुवक्तुं शक्नोति नमस्ते भगिनी हा नमस्ते भगिनी इच्छा अप्रत्ययात् गुरोश्च हलः शिद्भिधादिभ्योऽङ्ग चिन्ति पूजि कतिकुम्भि चर्चश्च आतश्चोपसर्गे न्यासश्रन्तो युच रोगाख्याम्नुवुल्बहुलं भगिनी रोगाख्यायाम्नुवुल्बहुलं रोगाख्यायान्वुल्बहुलं संज्ञायां विभाषाख्यानपरिप्रश्नयोरिञ्च पर्यायार्हर्नोत्पत्तिषु नुच पर्यायार्हर्नोत्पत्तिषु नुच पर्यार्हर्नोत्पत्तिषु नुच इतोपि अर्हर्नोत्पत्तिषु नुच आक्रोशे अनयनिः कृत्यल्युटो बहुलं कृत्यल्युटो बहुलं नपुंसके कृत्यल्युटो बहुलं नपुंसके भावेक्तः ल्युट् च कर्मणि च येन संस्पर्शात् कर्तुः शरीरं सुखं करणाधिकरणयोश्च पुंसि संज्ञायां गःप्रायेण गोचर संचर वह व्रज व्यजापन निगमाश्च अवेतृस्रोर्घञि ओके धन्यवादः भगिनी इदानीं गीता भगिनी अनुवदति वा अभ्यासं हलश्च इत्यतः श्रीगुरुभ्यो नमः हलश्च अध्यायान्यायोध्यावसंहाराधारावायाश्च Bihan is better. Udankonudake, correct? Jala
जालमानायः धनो घच ईशु ईशदुषु ईषद्दुःसुषु ईशदुषु हा, कृच्छ्राब्धेषु खल. I'm reading it from the split words, so I'm just getting a difference. Kartrukarmanoscha kriyoho ato yuch chandasi gatyarthebhyah अन्येभ्योऽपि गत्यर्थेभ्यः भगिनि छन्दसि गत्यर्थेभ्यः छन्दसि गत्यर्थेभ्यः अन्येभ्योऽपि दृश्यते वर्तमानसामीप्ये वर्तमानवद्वा वर्तमानसामीप्ये वर्तमानवद्वा आशंसायां भूतवच्च क्षिप्रवचने लृट् आशंसावचने लिङ् नानाध्यत्नवत् नानद्यतनवत् अध्यतन नानध्यतनवत् क्रिया अल्पप्राणः भगिनि अल्पप्राणः नानद्यतनवत् ओके yes नानद्यतनवत् क्रिया प्रबन्धः सामीप्ययोः भविष्यति मर्यादावचने वरस्मिन् कालविभागे चानहोरात्राणां परस्मिन् विभाषा लिङ् किमस्ति भगिनि तद् सम्यक् जातं लिङ् निमित्ते रैट् ओके लिङ् निमित्ते लृङ्क्रियादिपत्तौ भूते च once again लिङ् निमित्ते लृङ्क्रियादिपत्तौ लिङ् निमित्ते लृङ्क्रियादिपत्तौ भूते च ओताप्योः अलम् धन्यवादः क्षम्यतां भगिनि टू मेनी मिस्टेक्स् सारी इट्स् ओके पद्मावती भगिनि राम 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 ओताप्योः गर्हायां लडपिजात्वोः विभाषा कथमि लिङ् च किं वृत्ते लिङ् लृटौ अनवक्लुप्त्यामर्षयोरकिं वृत्तेऽपि ह्रस्वः अनवक्लुप्त्यमर्षयोरकिं वृत्तेऽपि किं किलास्त्यर्थेषु लृट् जातु यथोर्लिङ् यत्रयोः गर्हायां च चित्रीकरणे च शेषे रुडयदौ उत्ताप्योः समर्थयोर्लिङ् कामप्रवेदने कच्चिति संभावने लमिति चेत् सिद्धा प्रयोगे विभाषा धातौ संभावनवचने यदि हेतुहेत्मतोर्लिङ् इच्छार्थेषु लिङ् लोटौ समानकर्तृकेषु तुमुन् लिङ् च इच्छार्थेभ्यो विभाषा वर्तमाने विधि धन्यवादः उमा महेश्वर महोदय नमस्ते ओम श्री गुरुभ्यो नमः विधि निमंत्रणा मंत्रणाधीष्ट संप्रश्न प्रार्थनेषु लिङ् लोट्स प्रैषादिसर्ग प्राप्त कालेषु च लिङ्चोत्तमौर्तिके स्मे लोट अधीष्टे च काल समय वेलासु तुमन् लिङ् यदि अर्हे पृच्छत्र
आवश्यकातमन्नयोर्निधिः शुच्याच्च शिखिलिङ् च आशिशिलिङ् लोटौ तिक्तिथौ च संज्ञायाम् तिक्तौ च संज्ञायाम् तिक्तौ च संज्ञायाम् माङ्गिलुङ् स्मोत्तरे लञ्च उनादय इमो निवासगतजपोऽपगन इच्छाहलच्च व्योता हलश्च वोताप्योर्विधिः षोडश उनादय इगो निवासगतजपोऽपगन इच्छाहलच्च वोताप्योर्विधिषोडश विधिः षोडश विधिः षोडश पुनः उनादय इगो निवासगतजपोऽपगन इच्छाहलच्च वोताप्योर्विधिः षोडश इति पाणिनीयसूत्रपाठे द्वितीयाध्याये तृतीयपादः। धन्यवादः महोदय। धन्यवादः महोदय। इदानीं राघवेन्द्रराव महोदयः। राम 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 भगिनी। राम राम राम। इच्छा अप्रत्ययात् गुरोश्च हलः षिद्भिदादिभ्यों चिन्ति पूजिकथि कुम्भिचर्चश्च आतश्चोपसर्गे न्यासश्रन्तो युच रोगाख्यानाम्नुल्बहुलम् रोगाख्यायाम्नुल्बहुलम् संज्ञायाम् विभाषाख्यानपरिप्रश्नयोरिञ्च पर्यायार्हरणोत्पत्तिशुण्वुच आक्रोशेनञ्जनिः कृत्यल्युटो बहुलम् नपुंसके भावेक्तः ल्युट् च कर्मणि च येन संस्पर्शात् कर्तुः शरीरसुखम् करणाधिकरणयोश्च पुंसि संज्ञायां गः प्रायेण गोचरसञ्चरवः व्रजव्यजापणनिगमाश्च अवेतृस्त्रोर्घञ् हलश्च सम्यक् पठितम्। अग्रे सुब्बराव महोदय। नमस्कारः महोदय। नमस्कारः। हलश्च अध्ययन्यायोऽध्याव संहाराधारा वायाश्च वदङ्कोऽनुदके जालमानायः कनोघच ईशदुःसुषु कृच्छ्रार्थेषु कर्तृकर्मणोश्च भोक्न्योः आतोयुच्च छन्दसि गत्यर्थेभ्यः अन्येभ्योऽपि दृश्यते वर्तमानसामीप्ये वर्तमानवद्वा आशंसायां भूतवच्च क्षिप्रवचने लृटु आशंसावचने लिंग स्क्रीन नानद्यतनवत् क्रियाप्रबन्धसामीप्ययोः भविष्यति मर्यादावचने वरस्मिन् कालविभागे च नहोरात्राणां परस्मिन् विभाषा लिंग निमित्ते लृङ् क्रियातिपत्तौ भूते च। सम्यक् पठितम्। ओके, धन्यवादः, नमस्कारः। धन्यवादः। सुब्बलक्ष्मी महोदय। भूते च ओताप्योः गर्हायां लडपि जात्वोः विभाषा कथमि लिङ् च किं वृत्ते लिङ् लृटौ अनवक्लिप्त्यमर्षयोरङ्किं वृत्तेऽपि किं किला इतोपि एकवारं अनवक्लिप्त्यमर्षयोरकिं वृत्तेऽपि किं किलास्त्यर्थेषु लृट्
जातु यदोर्लिङ् यच्च यत्रयोः गर्हायाञ्च चित्रीकरणे च शेषेल्रुडयदौ यदौ उताप्योः समर्थयोर्लिङ् कामप्रवेदने कच्चिति संभावने लमिति चेत् सिद्धा प्रयोगे विभाषा धातौ संभावनवचने यदि हेतुहेतुमतोर्लिङ् इच्छार्थेषु लिङ् लोटौ समानकर्तृकेषु तुमुन् लिङ् च इच्छार्थेभ्यो विभाषा वर्तमाने विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु लिङ् सम्प्रश्नप्रार्थनेषु लिङ् विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु लिङ् सम्यक् पठितम् अस्तु धन्यवादः भगिनी राम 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 इदानीम् अनुराधा भगिनी नमस्कारः नमस्कारः लोट् प्रैषाति सर्ग प्राप्त कालेषु कृत्याश्च लिङ् चोर्ध्वमौहूर्तिके स्मे लोट् अधिष्ठे च कालसमयवेलासु तुमुन् लिङ् यदि अर्हे कृत्यतृचश्च आवश्यका धर्मण्ययोर्निनिः भगिनी आवश्यका धमर्ण्ययोर्निमिः आवश्यका धमर्ण्ययोर्निनिः इतोपि एकवारम् आवश्यका धमर्ण्य sorry that dharma was in the mind okay sorry आवश्यका धमर्ण्ययोर्निनिः कृत्याश्च चकीलिङ् च आशिशीलिङ् लोटौ तिक्तौ च संज्ञायां माङ्गी लुङ् स्मोत्तरे लुङ् च स्मोत्तरे लङ् च स्मोत्तरे लङ् च दृश्यते वा अन्ते उणादय इङो निवास व्यधज पोर अपघन इच्छा हलश्च वोताप्योर्विधि षोडश विधि षोडश इति पाणिनीय सूत्र पाठे तृतीयाध्याये तृतीयः पादः धन्यवाद भगिनी धन्यवादाः अन्ये केऽपि पठन्ति वा अहं पठामि वा भगिनि नमस्कारः हा नमस्कारः श्याम हा पठतु इच्छा इत्यत्र नमस्कारः नमस्कारः इच्छा अप्रत्ययात् गुरोशः अलः षिद्बिदादिभ्योऽङ् चिन्ति पूजि कति कुम्भि चर्चश्च आतश्चोपसर्गे कुत्र अस्ति न्यासश्रन्तो युच् रोगाख्यायां नुल् बहुलं संज्ञायां विभाषाख्यान परिप्रश्नयोरिञ्च पर्यायार्हर्नोत्पत्तिषु नुच् आक्रोशे न्यङ्यनिः कृत्यल्युठो बहुलं नपुंसके भावेक्तः ल्युट् च कर्मणि च येन संस्पर्शात् कर्तृशरीरसुखं करणयोश्च पुंसि संज्ञायां गः प्रायेण एकवारं पठामि पुंसि संज्ञायां गः प्रायेण
घः प्रायेण प्रायेण ओके गोचर गोचर संचर भ्रम वह ब्रज यजापन निगमाश्च गोचर ओके गोचर संचर वह व्रज व्यजापन निगमाश्च निगमाश्च ओके गोचर संचर वह ब्रज व्यजापन निगमाश्च अवेतृस्त्रोर्गै धन्यवादः भगिनि धन्यवादः अग्रे केपि पठन्ति वा नमस्ते भगिनी हा नमस्ते हलश्च अध्यायन्यायोऽध्यावसंहारा धारावायाश्च उदङ्घोनुधेके उदङ्घोनुधके उदङ्कोनुदके जालमानायः घनोघ च ईषत्सुषु कृच्छ्रातेषु कर्तृकर्मणोश्च भूक्रियोः आतो युच छन्दसि गद्यर्थेभ्यः अन्येभ्योऽभिदृश्यते वर्तमानसामीभ्ये वर्तमानवद्वाम् आशंसायां भूतवच्च श्रीप्रवचने लृट् आशंसावचने लिङ्ग नानध्यधनवत् क्रियाप्रबन्ध सामीप्ययोः भविष्यति मर्यादावचने वरस्मिन् कालविभागे चानहोरात्राणां परस्मिन् विभाषा लिङ्निमित्ते लृङ् क्रियाधिपतौ भूते च धन्यवादः भगिनी अन्ये केपि पठन्ति वा नमस्ते भगिनी हा नमस्ते भगिनी ओताप्योः गर्हायां लडपि जातोः विभाषा कथमि लिङ् च किंवृत्ते लिङ् ऋटौ अनवक्लृप्त्यमर्षयोरकिंवृत्तेऽपि किङ्किलास्त्यर्थेषु लृट् जातु यदो लिङ् यच्च यत्रयोः गर्हायाञ्च चित्रीकरणे च शेषे लृडयदौ उताप्योस्तमर्थयोर्लिङ् कामप्रवेदने कच्चिति संभावनेलमिति चेत् सिद्धाप्रयोगे विभाषा धातौ संभावनवचने यदि हेतुहेतुमतोर्लिङ् इच्छार्थेषु लिङ् लोटौ समानकर्तृकेषु तुमुन् लिङ् च इच्छार्थेभ्यो विभाषा वर्तमाने धन्यवादः भगिनी धन्यवादः धन्यवादः अन्ये केपि पठन्ति हा भवानी भगिनी हा पठतु मंत्रणादिष्ट संप्रश्न प्रार्थनेषु लिङ् लोट्स्
सर्गप्राप्तकालेषु कृत्याश्च लिङ्चोद्वमौहूर्तिके मे लोट अधिष्ठे च कालसमयवेलासु तुमुन् लिङ् यदि अर्हे कृत्यतृचश्च अर्हे कृत्यतृचश्च आवश्यकादमर्ण्ययोर्निः कृत्याश्च शकिलिङ् च आशिशीलिङ् लौटौ तिक्तौ च संज्ञायां माहि लुङ् मोत्तरे लङ् च उणादय इङो निवास यदजोपर उणादय इङो निवास यदजपोर अपदन इच्छा हलश्च भूताप्योर्विधिः षोडश विधिः षोडश इति पाणिनीयसूत्रपाठे तृतीयाध्याये तृतीयपादः। धन्यवादः भगिनी। अग्रे केपि पठन्ति वा? इच्छा अप्रचयात् गुरोश्च फलः षिद्भेदादिभ्यो न चिन्ति कथिकुम्भिचर्च आतश्चोपसर्गे न्यासश्रन्थो युच्छु रोगाख्यायां बहुलं संज्ञायां विभाषाख्यान परिप्रश्नयोरिच पर्यायार्हणोत्पत्तिषु नुच्छु आक्रोशेण कृत्यल्युटो बहुलं नपुंसके भावे क्तः ल्युच्च कर्मणि च येन संस्पर्शात् कर्तृशरीरसुखं करणाधिकरणयोश्च पुंसि संज्ञायां घः प्रायेण गोचरसंचर वह व्रज व्यजापन निगमाश्च अवेतृस्रोर्घै अस्तु भगिनि, अलं भगिनि, सम्यक् भगिनि, धन्यवादाः। अस्तु, अत्र अद्य समापयामः कक्ष्यां। मङ्गलं कुर्मः। येनाक्षरसमां नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्।